क्षेत्रस्य वजनामयकं यदेनेव ययामसि कामस्वं बोधयित्वास्तनानुडाधीधृतेः ॐ क्षेत्रस्य वजनामयकं यदेनेव ययामसि कामस्वं बोधयित्वास्तनानुडाधीधृतेः ॐ ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपते ब्रह्मणोऽधिपते ब्रह्मा शिवो मे अस्तु सदा शिवो ईशानमूर्ताय भैरवाय स्वाहा तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ॐ तत्पुरुषवक्त्राय भैरवाय स्वाहा अघोरेभ्यो दघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः ॐ अघोरहृदयाय भैरवाय स्वाहा वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय